वक्रतुंड महाकाय सूर्यकोटि समप्रभ निर्विघ्नं कुरु मे देव सर्वकार्येषु सर्वदा सरस्वती नमस्तुभ्यं वरदे कामरूपिणी विद्यारंभं करिष्यामि सिद्धिर्भवतु मे सदा। गुरुर्ब्रह्मा गुरुर्विष्णुः गुरुर्देवो महेश्वरः गुरुस्साक्षात् परं ब्रह्म तस्मै श्री गुरवे नमः। अस्तु, गत पाठे वयं प्रश्नपत्रिकायाः चर्चां कृतवन्तः आस्म। अद्यपि तत्र तस्मिन् पत्रिकायां तस्यां पत्रिकायाम् अग्रे गच्छामः तस्यां पत्रिकायाम् अग्रे गच्छामः तस्मिन् पत्रिकायां कः दोषः पुल्लिङ्ग अस्ति तस्यां पत्रिकायां सम्यक्। अस्तु, अत्र एकः श्लोकः दृश्यते अज्ञानतिमिरान्धस्य इति। पक्षिणा अस्ति बहिः, सन्ति। अस्तु, कः वक्तुमिच्छति अज्ञानतिमिरान्धस्य ज्ञानाञ्जनशलाकया? आङ्ग्लभाषायां कः अर्थः वक्तुम् इच्छति? जानाति वा एतत् एतं श्लोकम्? अज्ञानतिमिरान्धस्य ज्ञानाञ्जनशलाकया चक्षुरुन्मीलितं येन तस्मै श्रीगुरवे नमः। अज्ञानतिमिरान्धस्य अज्ञान द केटराक्ट् आफ् अज्ञान वन् हू रिमूव्स् द केटराक्ट् आफ् अज्ञान आन् मै ऐस् यूसिङ्ग् द ज्ञान अञ्जन means the anjana is the needle. I'm sorry, needle of jnana. One who removes my cataract in my eyes, for such a guru I prostrate to such a guru. Eyes are like closed. Remove the darkness of ajnana timira. Timira is like more like a covering on my eyes that I thought timira is darkness, right? Darkness, yeah, that's what I thought. Removing the darkness of ignorance. I thought timira is a condition in eye that it blurs your vision, kind of. That's how I understood it. At least there is a word in Malayalam, timiram, means like it's a cataract kind of a condition that on your eyes. Yeah, the ajnanam, which is in the form of a cataract making me blind, is the meaning of this word. The ajnanam, which is in the form of a cataract that is blinding me. Yeah. Ajnana timira andaha. तस्य पुरुषस्य किं भवति? तस्य पुरुषस्य चक्षुः उन्मीलितं भवति चक्षोः उन्मीलनं
भवति मेलनम् नेत्रोन्मीलनम् अस्ति किल नेत्रोन्मीलनम् इति कुत्र कुत्र श्रुतं कुत्र भवति नेत्रोन्मीलनम् क्षेत्र when they do the prana pratishtha or something satyam so milanam is make your eyes open right unmilanam so yada mandirasya mandire murtehe sthapanam bhavati mandire prathama varam first installation of the murti in a temple tatra stapati asti kala saha sarvam karyam samapritavan krutavan murti nirmanam krutavan kintu netrau eva nastaha नेत्रस्य उन्मीलनं न अभवत् तत्र भगवान् न पश्यति इदानीं किम् इत्युक्ते किमर्थम् इत्युक्ते तस्य नेत्रौ उन्मीलनं नेत्रयोः उन्मीलनं न अभवत् अतः प्रतिष्ठां कृत्वा मूर्तेः प्रतिष्ठां कृत्वा किं करोति स्तपतिः नेत्रयोः उन्मीलनं करोति एवम् उन्मीलनं नेत्रयोः उन्मीलनं करोति अनन्तरं भगवतः नेत्रौ अत्र सम्यक् भवति तदेव नेत्रोन्मीलनम् इति कुम्भाभिषेकसमये पूर्वं तत् कार्यं वेदकार्यं वैदिककार्यं भविष्यति एवमेव अत्रापि गुरुस्तोत्रे अस्ति चक्षुरुन्मीलितं यः करोति यः अन्धस्य चक्षुरुन्मीलितं करोति केन करोति कथं करोति ज्ञान अञ्जन शलाघया ज्ञान अंजन शलाकया करोति ज्ञान अंजन शलाकया दि शलाका इनफैक्ट शलाका मीन्स नीडल आई थिंक शलाका इज नीडल सो ज्ञान अंजन द नीडल व्हिच इज टिप्ड विथ नॉलेज यू नो लुक एट द वे दे इट्स विजुलाइज्ड द नीडल And at the tip of the needle, there is knowledge, it seems. So, you know, with that kind of a instrument. and Anjana is the black, what do you call it? Like the kajal kind of a thing that they do. Is it? Like they'll see, right? Like something. Anjana, correct. The ink kind of a thing. Like they'll have black background and there will water on top of it and they can see, they say like Anjana. I don't know. That's exactly. I think that's what it is. So it is that anjana. It is that paste. It is that paste which is put on the eyes. Correct. And both men and women used to do it those days. And so that anjana, the knowledge in the form of the anjana, and in the tip of the needle, with that kind of a needle, jnana anjana shalakaya. येन ज्ञानाञ्जनशलाकया चक्षुरुन्मीलितं भवति तस्मै श्रीगुरवे नमः सः एव गुरुः तस्मै श्रीगुरवे नमः अर्थः अवगतं वा इदानीम् अवगतम् सम्यक् अत्र गुरुस्तोत्रम् अस्ति किल अखण्डमण्डलाकारं व्याप्तं येन चराचरम् इति तत्र द्वितीयः श्लोकः किल अज्ञानत्रिमिरान्तस्य द्वितीयः श्लोकः
सम्यक् अग्रे गच्छामः. आचार्यात् पादमादत्ते पादं शिष्यस्वमेधया पादं स ब्रह्मचारिभ्यः पादं कालक्रमेण च. एतदपि सर्वे जानन्ति एव. अन्यः कः वक्तुम् इच्छति श्लोकस्य अर्थः? सुनीता. Knowledge comes, one quarter of the knowledge comes from acharya, teachers. Quarter of it comes from self-learning. But you are doing your study. Quarter of it comes from the fellow students. And quarter of it comes with time, as you could. Comes with time. यदा वयं कक्षायां तिष्ठामः तत्र तत्र गुरोः वाक्यं शृण्वन्तः स्मः. वि आर् लिस्निङ्ग् इन् अ क्लास् टु द टीचर्. तत्र पादमादत्ते तत्र एव ज्ञानस्य पादभागं पादांशः पादांशं वयं प्राप्नुमः. द्वितीयं पादं कुत्र? द्वितीयं पादं गृहं गत्वा यदा वयं प्रयत्नं कुर्मः, पठामः, गृहकार्यं कुर्मः, चिन्तनं कुर्मः. किमर्थं हसति भवती? गृहकार्यं कुर्मः, गृहकार्यं यदा कुर्मः तदा अर्थस्फुरणं भवति, अर्थस्फुरणं भवति तदा एव. एवमेव भवतु इति अर्थस्फुरणं भवति. तत्र पादम् अस्माकं स्वप्रयत्नेन पादं पादांशः ज्ञानस्य पादांशं वयं प्राप्नुमः. अनन्तरं मिलित्वा स्व स्व स्वबन्धुभ्यः स्वछात्रेभ्यः स्वब्रह्मचारिभ्यः मिलित्वा यदा चर्चां कुर्मः, यदा पठामः तदा अपि पत्रयं द्वितीयं कुर्मः. अनन्तरं कालक्रमेण शृणोति वा इदानीं? ब्रेकिङ्ग् अप् इन् बिट्वीन्. यस्. ब्रेकिङ्ग् अप् आफन् आर् नो? जस्ट् नौ, जस्ट् नौ, जस्ट् नौ. इट्स् अमेजिङ्ग्. अत्र इट् गिव्स् मी मेसेज् युवर् इण्टर्नेट् कनेक्षन् इस् अन्स्टेबल्. दट्स् नैस्. इट् गिव्स् मी अ फीड्बेक्. अनन्तरं चतुर्थं पादं कालं कालक्रमेण वयं प्राप्नुमः. सम्यक्. जलं कथं पिबामि, कथं फलं प्राप्नोमि, पेटिकायां भक्ष्याणि सन्ति, mama paropakara swabhavam katham tyajami. Oh, these are all based on the stories that we read in there. Yeah. Astu vayam evam kurmaha idani vayam kathayah nirmanam kurmaha kamena nirmanam kurmaha kurmaha va kurmaha samyak bhagya भवति. जलं कथं पिबामि? एकदा एकः काकः तृषितः भवति. एकदा एकः काकः तृषितः भवति. सम्यक्. अग्रे कः वदति? मोहिनी वा? काकः
what is it? Right. Akashe Udyanam Karoti. Akaha Akashe Udyanam Karoti. Tamvek. Rupa. Danim, Vayam Katha Nirmanam Kurmaha. Katha Nirmanam. Yes. Kaka. So Rukmani ji or my turn? I'll say. Oh. Mastu. Rukmani besti va tatra. Shall I turn? Vadatu Rukmani ma. Kakaha jalamartam flying kakaha jalama kakaha jalam jalam pibalaya jalam jalat jalartham jalartham uddayanam karoti uddayati uddayati searching kakaha jalam anveshanam karoti jalam anveshanam karoti searching anveshanam kakaha jalam anveshanam karoti anveshanam karoti anveshanam kritva kakaha ekam ghatam ఘటస్య సమీపే ఆగతవాన్ ఘటస్య సమీపే ఆగతవాన్ అగ్రే ఘటె కించిత్ జలం అస్తి ఘటే జలం అస్తి అస్తి వా ఆసీత్ వా ఆసీత్ ఘటే కించిత్ జలం ఆసీత్ అస్తి అతి కాకః చింతనం కరోతి కథం జలం పిబామి కథం అహం జలం పిబామి ఇది చింతనం కరోతి సమ్యక్ అగ్రే భాగ్యవాదః అస్తి ఏకం ఉపాయం సోచయతి That was the sentence before, right? Kakaha upayam. Kakaha ekam upayam chintitavan. काकः शिलाखण्ड एक शिलाखण्डः आनीतवान् पुनः वदतु काकः एक शिलाखण्डः आनीतवान् पुनः वदतु काकः ఏకః శిలాఖండః ఆనీత నో ఏకం ప్రథమా విభక్తి సర్వం ప్రథమా విభక్తి ఏవ నో నాట్ సర్వ కాకః ఏకం శిలాఖండం ఆనీతవాన్ సారీ సమ్యక్ అగ్రే కాకః శిలాఖండాన్ ఘటే స్థాపయత్ కాకః అనేకాన్ శిలాఖండాన్ ఘటే స్థాపయత్ అస్థాపయత్ సమ్యక్ శిలాఖండాన్ అస్థాపయత్
jalam upari jalam upari काकः सन्तोषेण काकः सन्तोषेण जलं जलं पीतवान् पीतवान् सन्तोषेण जलं पीतवान् सम्यक् जलं कथं पिबामि अग्रे गच्छामः वा आम् एक कथं फलं प्राप्नोमि वाक्य अस्ति शुनकस्य कथा वयं शृगालस्य कथा सम्यक् एकः शृगालः अस्ति एकः शृगालः अस्ति सः सः अतीव बुभुक्षितः अस्ति अतीव बुभुक्षितः अस्ति अग्रे अग्रे कः वदति एकस्मिन् दिने वने द्राक्षालतां दृश्यते दृष्टवान् एकस्मिन् दिने सः मार्गे द्राक्षालतां दृष्टवान् सः शृगालः अग्रे द्राक्षफलानि द्राक्षाफलानि कुत्र आसन् द्राक्षाफलानि उपरि आसीत् उपरि उपरि आसन् उपरि आसन् सः स्वीकर्तुं न शक्तवान् सः द्राक्षाफलानि द्राक्षाफलानि स्वीकर्तुं न स्वीकर्तुं प्रयत्नं कृतवान् किल प्रयत्नं कृतवान् कूर्दितवान् अनन्तरं कालः अनेकः अटेम्प्ट्स् वुड् बि अनेकवारं प्रयत्नं कृतवान् पूर्णं वाक्यं वदतु शुभ्रालः अनेकं प्रयत्नं कृतवान् अनेकवारं एकवारं द्विवारं त्रिवारं चतुर्वारं पञ्चवारम् अनेकवारं पुनः पुनः प्रयत्नं कृतवान् सः चिन्तयनं करोति अहं कथं फलं प्राप्नोमि चिन्तनं कृतवान् अहं कथं फलं प्राप्नोमि एवमेव चिन्तयति सः पुनः पुनः प्रयत्नं कृतवान् शृगालः फलं प्राप्तुं न शक्तवान् अनेकवारं प्रयत्नं कर्तुम् अपि फलं प्राप्तुं न शक्तवान् यद्यपि
यद्यपि शृगालः अनेकवारं प्रयत्नं कृतवान् तर्हि तद्यपि तदापि फलं प्राप्तुं न शक्तवान्. पुनः वदतु सती महोदय. यद्यपि शृगालः अनेकवारं प्रयत्नं कृतवान् तथापि फलं प्राप्तुं न शक्तवान्. तदापि तथापि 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 फलं प्राप्तुं न शक्तवान्. तथापि तथापि फलानि और् फलं प्राप्तुं न शक्तवान्. प्राप्तुं न शक्तवान्. सम्यक्. अग्रे सः फलं न प्राप्तुं शक्नोति अतः सः चिन्तितवान् यत् फलानि आम्लानि अस्ति आम्लानि भवन्ति. यत् फलानि द्राक्षाफलानि आम्लानि इति वदति. सफलं न प्राप्तुं शक्नोति अतः सः चिन्तितवान् द्राक्षफलानि आम्लानि इति चिन्तितवान्. द्राक्षाफलानि आम्लानि आम्लानि किमर्थं सः एवं चिन्तितवान्? सः चिन्तितवान् यतः सः द्राक्षफलं न प्राप्तुं शक्नोति. द्राक्षाफलानि आम्लानि अतः इदानीम् अस्माकं प्रयत्नमेव न आवश्यकम् इति मनसि चिन्तनमासीत्. न आवश्यकम् इति किञ्चित् शोकेन प्रायः शोकमपि प्रायः आसीत्. How do you say that? It puts the blame on the grapes. प्रायः द्राक्षाफलानि आम्लानि अतः मम प्रयत्नं न आवश्यकम् मया मम प्रयत्नं व्यर्थं भवति अतः इदानीम् अहं प्रयत्नं न करोमि प्रयत्नं त्यजामि. सम्यक्. परन्तु भक्षणार्थं किं करोति? परन्तु bhakshanam or he was hungry in the first place, right? What will you do for food? Go to something that is lower, it won't go for the higher ones. Oh, okay. I think the story for that is different than what we are telling. The story for this is like you blame the situation instead of trying your best. Yeah, like you don't want to take the blame. Right But then at the end of the day he is the loser, right? Like the lower one. See, like wherever you have to do hard work, it will not try, it will give up, and then it gives up and then tries to justify by saying it's not worth it, right? Yeah. I could say like this in ataha kathayah atayah saramshah kah nitih ka niti asti yada swasya karyam purnam karomi par karomi swasya स्वस्य योग्यता नास्ति. यदा स्वस्य योग्यता नास्ति तर्हि योग्यता नास्ति इति स्वीकरोतु. न तु वदतु कार्यं कठिन, न तु वदतु फलानि आम्लानि अस्ति सन्ति इति. सम्यक्. यदि कार्यं कुर्मः कार्यसिद्धिः यदि न भवति तर्हि अन्येषु विषयेषु ब्लेम् अन्यान् विषयान् प्रति निन्दां मा करोतु. आरोपणम् आरोपणं मीन्स् आरोप ऐ थिङ्क् आरोप इस् आल्सो टु ब्लेम् निन्दा. ओके, आरोप इस् टु ब्लेम्. अस्तु. Ninda is more like putting it down, right? Putting scolding. Akshepa also is blame.
Akshepa is the object. Object. Akshepa primarily used for objection. Yeah. Sometimes it may be used for blame also, I think. We don't know. Yeah. Inda, Aropaha, Akshepaha. Samyak. Samyak. Agre Gachamaha. Petikayam Bhakshyani Santi. Katam Jananti Va Sarve. Is the snake charm and the mouse? Yeah, the snake charm. Ahi tundikaha. अहितुंडिकः कथं जीवनं करोति सर्पान् गृहीत्वा प्रदर्शनं कृत्वा प्रदर्शनं कृत्वा किमर्थं जनाः किमर्थं एतद् इच्छन्ति Sorry, what was the question? We can't hear. The breaking up, Jake Maji. Whose turn is it next? I think Sunita started, right? Yeah, so then Sunita, Sunita Ramayya. Oh, okay. Once, Ekada Saha, Patni Putrena Saha, Anya Nagramam. एकदा सः सर्पं गृहीत्वा गृहे स्थापयित्वा अन्यनगरम् अन्यग्रामं पत्नीपुत्रेण सह गतवान् पत्नीपुत्रेण पत्नीपुत्रेण इत्युक्ते समासः अस्ति प्रायः तत्र पत्न्या सह पुत्रेण सह गतवान् ग्रामं गतवान् पुत्राभ्यां सह पत्नीपुत्राभ्यां सह पत्नी पुत्राभ्याम इट डिपेंड्स ऑन द समास टाइप द्वंद्व समास पुत्राभ्याम अदरवाइज पत्न्या सह पुत्र पत्न्या पत्न्या पुत्रेण च सह पुत्रेण गतवान् अस्तु सम्यक् अग्रे अनेक दिनानि पुनः गृहं न आगतवान् अनेकानि दिनानि तत्रैव ग्रामे एव तिष्ठति सः परिवारेण सह अस्तु अग्रे पेटिकायां स्थित्वा सर्पः got hungry bubuksha anubhavati
punaha petikayam stitva sarpaha petikayam stitaha sarpaha stitasah sarpaha how do you say hungry bubuksha right bubuksha bubuksha bhavati पेटिकायां स्थितः सर्पः प्रथमाविभक्ति सर्पः अनन्तरं बुभुक्षाम् अनुभवति पेटिकायां स्थितः सर्पः बुभुक्षुः भवति अग्रे गृहे एकः मूषकः अस्ति गृहे एकः मूषकः अपि अस्ति मूषकः पेटिकायां दृष्ट्वा मूषकः पेटिकां दृष्ट्वा चिन्तयति पेटिकायां भक्ष्याणि सन्ति चिन्तयति पेटिकायां भक्ष्याणि सन्ति सम्यक् मूषकः एवं चिन्तयति भक्ष्याणि कथं प्राप्नोमि अहं रन्ध्रं करोमि इति अहं कस्य रन्ध्रं करोमि पेटिकायां रन्ध्रं करोमि इति चिन्तयति पेटिकायाः रन्ध्रं करोमि इति चिन्तयति पेटिकायाः रन्ध्रं करोमि चिन्तयति अनन्तरं पेटिकां रन्ध्रं कृत्वा सः पेटिकायाः अन्तः प्रविशति पेटिकायाः अन्ते प्रविशति अन्तः अपि साधु अन्तः प्रविशति सुनीता वा मूषकः पेटिकायां मूषकः सर्पस्य मुखे वेंट इनसाइड सुप्तस्य सर्पस्य मुखे सर्पः सुप्तः न आसीत् तर्हि निद्रा न आगच्छति किल सर्पस्य आश्चर्यः भवति सर्पस्य आश्चर्यः किमेतत् ईश्वरः मम मुखे भोजनं मम बुभुक्षां ज्ञात्वा मम मुखे एव स्वप्रयत्नं विना दत्तवान् प्रायः पूर्वस्मिन् जन्मे किमपि पुण्यं कृतवान् दुर्भाग्यः सर्पस्य सौभाग्यः पुनः वदतु अहो I'll tell you the thing exactly how it was. अहो मूषकस्य दुर्भाग्यः सर्पस्य सौभाग्यः पूर्वजन्मे मूषिक किञ्चित् पापं कृतवान् सर्पः किञ्चित् पुण्यं कृतवान् अहो सर्पस्य मूषिकस्य दुर्भाग्यः
sarvasya saubhagya. Very good. Samyak, samyak. Asti. Agre. Gachamah va? Yeah. This is the Sadhu story. Scorpion story? My story. Sadhu. Was it Sunita Ramaya or my finished? Bhagya. Bhagya. I always get the first sentence. Ekata. Ekata. Ekata Sadhu. Ganga Tire, is it? Okay. Banks of the river. Ekaha Sadhu Asit. Ekaha Sadhu Asit. I'll try the second one too because I always get the simple one. Saha Nadyam Snanam. Snanam Kartum. Nadyam Gatavan or Prav. Kartum Gatam. Saha Nadyam Snanam Kartum Gatavan. Same. Nadi Tire Ekaha Vrushchikaha Asti. Nadi Tire Ekaha Vrushchikaha Asti. Nadi Tire? It's on the water, floating. In the water. In the water. Nadyam. Pravahe. While he was taking his bath, he saw the rest. Yeah, like it was coming into the water, it's on the shore and it will. It was drifting in the river. And he tries to put it on the shore. Right? It could be Nadya. Nadyaha Pravahe. Pravahe. Nadya Masit. Nadya Neva Asit. Anandaram? Prishchika Nadya Masit. Agre. My turn. Okay. Sadhu Vrichikaha Jales outside. He was trying to Sadhuhi Prayatanam Karoti Vrichikaha Srikritavan. This came out from water. Okay, Rupa, can you complete that sentence? Sadhu Vishchaka Swikritvan Nadi Tire Sthapayami Pratnam Karoti. Sthapayitam? Sthapayitam. No, he could not do it. Acha, sthapayitam Pratnam Karoti. Krutavan. Sadhu Krupaya Chintayati. Kim Chintayati? Aham. Kasya. Pakaram karo. Karma. Sahayam. Pakaram karo. Evam chintayitva. Evam chintayitva. No. Same is like. Sadhu hastena vrushchika. Vrushchikam grihitva. Hastena vrushchikam grihitva. Nadi tire sthape. Sthapayitum prayatnam karoti. Prayatnam kritava. Hastena grihitva. Grihitva. Nadi tire. Nadi tire. Sthapayitum prayatnam kritava.
प्रयत्नं कृतवान् तदा वृच्छिकं तदा वृच्छिकः साध्वोः हस्ते दंशति अधोः वृच्छिकः दशति दशति साधोः हस्ते साधोः हस्तं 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 दशति दशति हस्तं दशति साधुः ओके गो या यु कंटिन्यू नो ओके हस्तं दशति साधुः साधुः पुनः वृश्चिकस्य साहाय्यं साधुः वृश्चिकं नदीं त्यक्तवान् साधुः झटिति झटिति What does that mean? What is jhati? Quickly. Immediately? Immediately or something? Immediately. Taktavan. Andhra. Punaha sadhuhu vrischikam grihitva naditire sthapitum prayatnam krutavan. Punaha. Sthapitum krutavan. सहायं दत्तवान् पुनः अपि अनन्तरं किन्तु पुनः एकवारं वृश्चिकः साधोः हस्तं दशति पुनः दशति साधोः हस्तं दशति पुनः पुनः साधुः झटिति We can keep on doing this. Yeah. No? round and round. Introduce the next character. The person standing on the reverse side. So, we should say sadhu. Ekah purushah nadi tire asit. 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 Sa kim kurvan asit? Sa drishtavan. Pashyan asit. Pashyan asit. पश्यन् पश्यन् एतद् एतद् इस् देयर् वाचिङ्ग् साधोः दृष्टान्तम् साधोः उपक एतत् प्रसङ्गम् एतत् प्रसङ्गं पश्यन् आसीत् एतत् प्रसङ्गं पश्यन् आसीत् प्रसङ्गं पश्यन् एतत् प्रसङ्गं पश्यन् आसीत् सः पृच्छितवान् भवान् किं करोति बिकास् यु आर् हेण्ड् इस् ब्लीडिङ्ग् वै यु आर् डूयिङ्ग् दिस् वृच्छिकः भवान् किम् उपकारं करोति किमर्थम् उपकारं करोति भवान् वृश्चिकः दुष्टः अस्ति भवान् किमर्थं वृश्चिकाय उपकारं करोति उपकारं करोति साधुः
replied sadhu uttavan sadhu uttavan vishchikah durjanah parantu mama swabhavam paropakaram प्रथमं वृश्चिकस्य स्वभावः कः इति वक्तम् ओके राइट साधु उक्तवान् वृश्चिकस्य स्वभावः इस्टु स्टिंग बाइट दशनम् एव कस्य स्वभावः स्वभावः दशनम् एव अग्रे मम स्वभावः मम स्वभावः परोपकारं परोपकारं कर्तुं परोपकारं मम जीव मम स्वभावः परोपकारं कर्तुमेव परोपकारः परोपकारं कर्तुमेव अहं परोपकारं करामि वृश्चिकः दशति अहं परोपकारं करोमि वृश्चिकः स्वभावं न त्यजति अहमपि स्वभावं न त्यजामि मम स्वभावं न त्यजामि वृश्चिकः तस्य स्वभावं न त्यजति त्यक्तुं न शक्नोति अहं कथं मम स्वभावं ending to that too. Yeah. The shloka, shloka goes with it. No, I don't know the exact shloka, but I can say it in sentence. Sajjanasya upakaraha sarve karoti. Parantu dushtanam upakaraha karaniyam eva true upakara. अपकारः उपकारः इति अस्ति ते जो ऐम सेइंग जो दोस हु डू द अपकार डूइंग उपकार टू देम इज द रियल सज्जना तम स्वभाव हाउ डू वी से दैट दोस हु ते अपकारिषु उपकारेषु यः उपकारं करोति साधुत्वे को गुणः साधुत्वे स्लोली इट्स कमिंग नॉट वर्ड बाय वर्ड इट इज कमिंग उपकारेषु उपकारेषु यः उपकारं करोति साधुत्वे को गुणः I'm sure if you Google it, you'll find it. Samyak. Aham viraktaha sada triptaha. That's a good one. Katham nirmanam kartam icchati va bhavantaha? Chanakyasya katha. Chanakyasya katha asti. Chandragupta Maurya Chanakya. अग्रे कः वदतु अहं
You get it again. No, I'm which one is this? Oh, Chanakya story. Yeah. Yeah. चाणक्यः चन्द्रगुप्तमौर्यस्य मन्त्रिः पंतप्रधानः आसीत् एकदा चाणक्यः विक्रमादित्यस्य मन्त्रिः आसीत् चन्द्रगुप्तस्य मन्त्रिः आसीत् अग्रे ग्रामात् बहिः वसन्ति अवसत् स ग्रामात् बहिः निवसति स्म अवसत् इस् मोर् एप् बिकास् इट् वास् वेरि लाङ्ग् बेक् या स अवसत् अस्तु सः ग्रामात् बहिः कुटीरे अवसत् ग्रामात् बहिः कुटीरे अवसत् कुटीरे अवसत् अनन्तरम् I don't remember the story very well, but Danam. Yeah, somebody gives blankets. Blankets, right? Yeah. But I am not able to recall it completely. Kutire. The king gives the blankets to the mantri, yeah. Asking him to distribute it among the poor. Yeah. Oh, Drupaha. Drupaha blankets. Kambali, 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 kambali. Kambali. Kambalaha. We use that in Kannada also. Kambali. Kambali is Telugu mantra we use. Yeah. Okay. Drupaha. Chanik. Kambali. Kambali or Kambalaha? Kambalaha. Kambalaha. Yeah, Kambalaha. Kambalaha. Chanikyam. ददाति दत्तवान् पुनः वदतु पुनः वदतु नृपः कम्बलाः चाणक्यं ददात् नो चाणक्यस्य ददाति हौ मेनि प्रथम विभक्ति फार् नृपः अण्ड् कम्बला बोत् नृपः पुनः वदतु पूर्णं वाक्यं वदतु नृपः चाणक्याय कम्बलान् ददाति ददाति नृपः चाणक्याय कम्बलान् ददाति अस्तु अग्रे किमर्थं ददाति इति वक्तव्यं वितरणार्थं पूर्णं वाक्यं किम् दरिद्रेभ्यः वितरणार्थं कम्बलान् ददाति नृपः कम्बलान् ददाति अन्येभ्यः दरिद्रेभ्यः वितरणार्थं दरिद्राणां वितरणार्थं नृपः कम्बलान् ददाति चाणक्याय अग्रे चाणक्यः तान् कम्बलान् तस्य कुटीरे स्थापयित्वा दट् नैट् हि स्लीप्स् रात्रौ सुप्तवान् सुप्तवान् स्वपति इस् टु ड्रीम् निद्रां करोति निद्रां करोति पत्न्याः सह निद्रां कृतवान् बट् ही इस् स्लीपिङ्ग् ऑन अ मैट राइट
He does not see. I'm just saying he slept in the kutira. Agree. Next, Bhagya. Ratrau Kaschana Choraha Kechana, because Bahuvachana, Kaschana will be singular. Ratrau Kechana Choraha Kutiram Pravishanti. To steal the Kambalam. Kutiram Pravishanti. Samyak. Agree. Chora Kambalam Pashyanti. Choraha Kambalan Pashyanti. Agree. No, Kambalan Apahartam Kutiram Pravishyanti. Mohiniji, you had to take the next sentence. You have to be on my side. He accepted it. Choraha Kambalan Pashyanti. Choraha Chanakyam Pashyati. Bhojayati Pashyati. Chanakyaha Kambale Kambalipari. Teal, right? What do they think looking at the blankets? That's your sentence. Why is he not sleeping on the blanket? Right? Yeah. They want to steal the blanket. Why is he not using the blanket? Yeah, why is he not using it? Kimartam kaha choras choranam kaha ascharyah. Choranam kaha ascharyah. Choranam ascharyam. No, Mohini's turn. Rukmini, wait. She's trying to. Okay. Let's not leave her. Choraha anekani kambalani pash pashyati iti chintayati ascharyena iti chintayati anekani kambalani santi kintu chanakyaha kate is it kimartam kate yashi Kate on the mat, right? He's sleeping on the mat. Kimartham, what is the mat? Kate. Kate. Yadyapi shaityam bhavati. Tathapi. Tathapi kimartham chanakyah kambalam vina. Kate. Nidram karoti. Kashtam anubhutva anubhuya nidram karoti iti choranam ascharyah. Thanks for finishing that sentence, Jay. Now you have to repeat the whole thing. Agre kaha vadati. And now Rukmini. God. Choraga Ashcharyam they ask him. I don't remember. Yeah, this. They wake him up and ask. Yeah, I now wake him up. Wake him up now in some They can't figure out why. Wake him up in Sanskrit, not in English. Wake him up in Sanskrit. Uttishtatu. Time for Chanakya's dialogue. Chanakya choranam ascharyam drishtava. No, he was sleeping. You have to wake him up first. Chanakya uttishta. Uttidama. Hey, Chanakya.
एतेन कुतूहलेन कुतूहलेन चाणक्यः उत्थितवान् किल चोराणां परस्परे संवादः अभवत् किमर्थम् एवम् इति किमर्थम् एवम् आश्चर्यः अस्ति एवं वयं वयं वयम् अपहर्तुम् अर्हामः वा इति मनसि मनसि तीव्रचिन्ता अभवत् एका वदति गच्छामः स्वीकृत्य कम्बलान् स्वीकृत्य वयं गच्छामः एकः अनेकः अन्यः वदति न न मास्तु एतद् अधर्मः अस्ति इति एतेन कुतूहलेन चाणक्यः उत्थितवान् प्रथमं तु चोराः लज्जा अनुभूतवान् लज्जा द एंड देन वन्स ही एक्सप्लेन्स व्हाई देन द लज्जा इज रिमेंबरिंग ऑल द सीक्वेंसेस टू या शी रिमेंबर्स वेरी वेल लाइक सेंटेंस बाय सेंटेंस अनंतरम ते चाणक्यम न अग्रे अग्रे चोराः चाणक्यं पृष्टवान् पृष्टवन्तः अनेकानि कम्बलानि सन्ति तथापि भवान् कटे किमर्थं निद्रां करोति तदा चाणक्यः वदति अहं विरक्तः सदा तृप्तः इति मास्तु दोषः अस्ति तदा न उक्तवान् सः उक्तवान् एतान् कम्बलान् सन्ति एतत् कम्प्लानि एतानि कम्प्लानि मम नास्ति एतानि कम्प्लानि मम नास्ति मम उपयोगार्थं नास्ति नृपः मम कृते मम कृते नास्ति मम कृते नास्ति एतानि कम्प्लानि दरिद्रजनानि दत्तुं नृपः दत्तवान् सो एतानि कम्बलानि दरिद्रेभ्यः दातव्यं दातव्यं श्वः दातव्यम् अतः अहं न उपयोगामि उपयोगं न करोमि उपयोगं कर्तुं न शक्नोमि न अर्हामि उपयोगं कर्तुं न अर्हामि अहं तु विरक्तः अहं सन्तुष्टम् अहं तु विरक्तः सन्तुष्टम् अस्ति इति चाणक्यं वदति सदा तृप्तः इति चाणक्यं वदति इति चाणक्यः वदति अहं सदा तृप्तः अहं विरक्तः अस्मि अतः अहं स इति चाणक्यः वदति अग्रे इदं श्रुत्वा चोराः लज्जम् अनुभवन्ति अनुभवन्तः
anubhavanti lajja anubhavam lajja praha lajjam anubhavanta etat krutva choraha lajjam anubhavanta anubhutavanta anubhutavanta anubhutavan anubhutavantau anubhutavantah samyak they left stealing they stopped the tyatva the chauryam tyatva is it I don't know the chauryam choratvam tyatva so was it there or are you making it up or was it there chauryam has another meaning altogether I think it is shave a head right oh no chauryam that is ksha right that is different the chauryam atra to chauryam oh chora buddhim tyaktva choraha chora buddhim tyaktva sajjanaha abhavan buddhi to tyaktva they started working hard and became sajjanaha chaurabuddhim tyaktva shrama jeevanam they adapted shrama jeevanam jeevanam aarambhavantah and they donated a few more blankets that's an extra addition to the story what do we call for statesman I remember some word I wrote down somewhere not politician but statesman because chanakya is a statesman mutsadi is what we say in kannada what is it in statesman pauraha no statesman because he was not a politician he was a statesman he was just not a mahamantri is also correct like how we say for modi no modi is not just a politician he is a statesman he is nyaya shastra Utsadi, I don't know whether that's word there in Sanskritum also. Okay, there is Nitignya here. I guess one who knows the law, right? Nitignya. Nitignya, Niti Sthapakaha. Nati is not a judge, but he's he knows. Dharmagnya. Dharmagnya. The visionary. Nayatantrajnah. They want to do like Sardar Vallabhai Patel or Gandhi. They thought about the country. They didn't care for the post. Nayatantrajnah. So what would be that word in Sanskrit? Samyak. So they adharmakaryam tyaktva tatah param mena jeevin shrama jeevanam kritavantah. Shramena अन्येषां परोपकारं कृतवन्तः स्वजीवनं अंगीकृतम् आई हैव टू बी एंड वी हैव नवरात्रि पूजा आई थिंक सॉरी नवरात्रि इज गोइंग ऑन टुडे सप्तमी पूजा या वी विल स्टार्ट नाउ एक्चुअली अत्र किमपि विशेषः अस्ति वयमपि किञ्चित् चर्चां कुर्मः नूतने द्वि संस्कृते कक्ष्ये स्तः नूतने द्वे संस्कृते कक्ष्ये स्तः तेषां प्रति इदानीं किञ्चित् चर्चां कुर्मः अतः इदानीं समापयामः प्रार्थनाय ॐ सर्वे भवन्तु सुखिनः सर्वे सन्तु निरामयाः सर्वे भद्राणि पश्यन्तु मा कश्चित् दुःखभाग् भवेत् ॐ पूर्णमदः पूर्णमिदं पूर्णात् पूर्णमुदच्यते
పూర్ణస్య పూర్ణమాదాయ పూర్ణమేవశిష్యతే. ఓం శాంతి శాంతి శాంతి. హరి ఓం శ్రీ గురుభ్యో నమః. హరి ఓం. Jaikumarji, we never got the results of our preparing for Parichaya and we don't even have results of Pravesha. You know, the Bangalore... Sajeev, can you stop recording? Shanti.